नमस्सर्वेभ्यः संक्षेप रामायण वर्गार्थं सर्वेषां स्वागतं। ध्येयमन्त्रेण आरम्भं कुर्मः। पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरम्। संस्कृतस्य प्रसाराय नैजं सर्वं ददाम्यहम्। संस्कृतस्य सदा भक्तो वन्दे संस्कृतमातरम्। संस्कृतस्य कृते जीवन् संस्कृतस्य कृते यजन् आत्मानम् आहुतं मन्ये वन्दे संस्कृतमातरम्। वन्दे संस्कृतमातरम्। वर्गं चालयितुं डॉक्टर रामचंद्र महोदयं प्रार्थयामि। तदपूर्वं श्लोकपारायणं भविष्यति। हे जानकीशवरसायक चापधारिन् हे विश्वनाथ रघुनायक देवदेव हे राजराज जनपालक धर्मपाल त्रायस्वनाथ भरताग्रज दीनबन्धो यः पिबन् सततं रामचरितामृतसागरम् अतृप्तस्तं मुनिं वन्दे प्राचेतसमकल्मषम्। प्रविश्यतु महारण्यं रामो राजीवलोचनः विराधं राक्षसं हत्वा शरभङ्गं ददर्शः सुतीक्ष्णं चाप्यगस्त्यं च अगस्त्यभ्रातरं तथा अगस्त्यवचनाच्चैव जग्राहैन्द्रं शरासनम् खड्गं च परमप्रीतः तूणी चाक्षयसायकौ वसतस्तस्य रामस्य वने वनचरैः सह ऋषयोऽभ्यागमन् सर्वे वधायासुररक्षसाम् स तेषां प्रतिशुश्राव रक्षसानां तदा वने प्रतिज्ञातश्च रामेण वधः संयतिरक्षसाम् ऋषीणामग्निकल्पानां दण्डकारण्यवासिनां तेन तत्रैव वसता जनस्थाननिवासिनी विरूपिता शूर्पणखा राक्षसी कामरूपिणी ततः शूर्पणखावाक्याद् उद्युक्तान् सर्वरक्षसान् खरं त्रिशिरसं चैव दूषणं चैव राक्षसं निजघानरणे रामः तेषां चैव पदानुगान् वने तस्मिन् निवसता जनस्थाननिवासिनां रक्षसां निहतान्यासन् सहस्राणि 14 ततो ज्ञातिवधं श्रुत्वा रावणः क्रोधमूर्छितः सहायं वरयामास मारीचं नाम राक्षसम्। रामाय रामभद्राय रामचंद्राय वेदसे रघुनाथाय नाथाय सीतायाः पतये नमः। महर्षि वाल्मीकि
श्रीरामं च नत्वा अद्यतन संक्षेप रामायण वर्गस्य प्रारंभं कुर्मः। परह्यः अयोध्यायां बालरामस्य प्राणप्रतिष्ठा सुसंपन्ना, संपूर्ण लोके सर्वे न केवलं भारते भारत इतर देशेषु अपि तं कार्यक्रमं दृष्ट्वा आनंद अश्रु प्रवाहयुक्ताः जनाः इति वयं ज्ञातवन्तः। अतः अस्माकं जीवनकाले एषः कार्यक्रमः अभवत् इति अस्माकं भाग्यम्। पुनः बालरामस्य चरणारविन्दे मदीय नमस्कारान् समर्प्य अद्यतन वर्गस्य प्रारम्भं कुर्मः। गतवर्गे शूर्पणखा श्रीरामं दृष्टवती, तस्य उपरि प्रेम भावं प्राप्य तस्य पुरतः गत्वा सा प्रार्थितवती, पत्नीरूपेण मां स्वीकरोतु इति। सः निराकृतवान्। अग्रे लक्ष्मणं प्रार्थितवती, सः अपि निराकृतवान्। इतस्ततः सा गतवती। एवं श्लोकं दृष्टवन्तः। तेन तत्रैव वसता जनस्थाननिवासिनी विरूपिता शूर्पणखा राक्षसी कामरूपिणी। जनस्थाननिवासिनी स्वभावेन क्रूरूपिता शूर्पणखा, किन्तु तस्याः सामर्थ्येन इच्छानुगुणं रूपप्राप्तिः तस्याः विषये साध्या, तादृशी शक्तिः तस्याः, तादृशी राक्षसी। आगतवती, रामं दृष्टवती, लक्ष्मणं दृष्टवती, सा निराकृता, अतीव दुःखिता। एतत् सर्वम् अग्रे विस्तारेण वाल्मीकिना वर्णितः। अत्र केवलं संक्षेपरामायणं किल, अतः संक्षेपेण नारदः निवेदयति। अस्मिन् सन्दर्भे चम्पूरामायणे शूर्पणखायाः अवस्थां कथं वर्णितवान् अस्ति भोजमहाराजः। उभयकूल समस्थित शाद्वल भ्रम गतागत खिन्न गवीदशाम्। एका धेनुः तृणचर्वणार्थं यदा पश्यति, उभयकूलं, तत्र स्थानद्वयम् अस्ति। प्रथमम् एकं स्थानं पश्यति, सम्पूर्ण तृणमयम् अस्ति। आहा, तत्र अहं गच्छामि, खादामि इति तत्र गत्वा
चर्वणं करोति किञ्चित् समयम् अनन्तरं पुनः पश्यति अपरपार्श्वे पूर्णतृणमयमस्ति अतः तत्र गत्वा अहं खादामि इति तत्र गच्छति। एवं स्थानद्वयं किञ्चित् तत्र भूत्वा पुनः तत्र गत्वा पुनः तत्र आगच्छति। यथा धेनुः भवति करोति तादृशी अवस्था आसीत् शूर्पणखायाः। रामं दृष्टवती, सः निराकृतवान्, लक्ष्मणं प्रति गतवती, सः अपि निराकृतवान्, पुनः रामः पुनः लक्ष्मणः, तादृशम् इतस्ततः सा गतवती। तद् कथमस्ति? गवीदशाम् धेनोः दशामिव तृणं दृष्ट्वा उभयत्र स्थानद्वयेपि तृणं दृष्ट्वा यथा धेनुः संचरति तथा आसीत् इति। तमिळ् भाषायाम् एका उक्तिः अस्ति, इक्करैकि अक्करै पच्चै इति। तादृशं धेनोः या अवस्था अस्ति तादृशी अवस्थायाम् आसीत् शूर्पणखा। समानचिन्तनं किन्तु भिन्नरीत्या उक्तवान् अस्ति कालिदासः। नदीव उभयकूलभाक् इति। उभयकूलं तत्र तीरद्वयम् अस्ति, नदी प्रवहति, तत्र एकपार्श्वे तीरं गच्छति, पुनः अन्यपार्श्वम् आगच्छति, अन्यतीरम् आगच्छति। यथा नदी प्रवाहः तत्र उभयकूलं भवति, तीरद्वयमपि इतस्ततः गच्छति, तादृशी अवस्था आसीत् शूर्पणखायाः इति। एवं शूर्पणखा निराकृता, तेन कारणेन अत्यन्त दुःखम् अनुभूतवती, कोपम् अनुभूतवती। अतः अग्रे किं कृतवती? अहं किं करोमि, मम शक्तिं प्रदर्शयामि इति चिन्तयित्वा ततः शूर्पणखा वाक्यात् उद्युक्तान् सर्वरक्षसान् खरं त्रिशिरसं चैव दूषणं चैव रक्षसम्। झटिति राक्षसगणान् आहूतवती। पाकं बलं पश्यतु इति प्रदर्शयितुं सा खरं त्रिशिरसं दूषणम् इत्यादि रक्षसान् सा आहूतवती। न केवलम् एकः राक्षसः इति न, तैः सह पदानुगान् अन्य सैनिकाः अपि सन्ति, अन्य राक्षसाः अपि, राक्षस समूहः, सर्वान् सा आहूतवती। सा आहूतवती इति कारणेन तस्याः शूर्पणखायाः वाक्यं श्रुत्वा तस्याः रक्षणार्थं ते सर्वे राक्षसाः समागताः। ततः नाम अत्र यदा सा रामेण लक्ष्मणेन च निराकृता, न केवलं निराकृता, तस्याः नासिकाकर्तनम् अभवत्, कर्णकर्तनम् अभवत्, एवं तस्याः अपमानः जातः। तदनन्तरं क्रुद्धा सा रामलक्ष्मणयोः वधनिमित्तं राक्षसगणान् आहूतवती। कान् आहूतवती इति अत्र उल्लेखः कृतः। खरः त्रिशिरसः, त्रिशिरस्, अनन्तरं दूषणः।
खरदूषणादि राक्षसान् ससैनिकान् राक्षसान् सा आहूतवती। किम् अभवत्? अनन्तरं ते अपि उद्युक्तान्, तस्याः वाक्यं पालयितुम् उद्युक्ताः ते। नाम रामलक्ष्मणयोः वधार्थं ते सिद्धाः इति। किन्तु किं जातम्? निजघानरणे रामः तेषां चैव पदानुगान्। किन्तु रामः रणे युद्धे निजघान हतवान्, पदानुगान् सर्वराक्षसान्, खर दूषणादि राक्षसान् सर्वान् हतवान्। अतः अत्र करदूषण वधः अत्र उक्तः। अग्रे वने तस्मिन् वसता जनस्थाननिवासिनां रक्षसां हतान्यासन् सहस्राणि 14। यदा तस्मिन् वने यदा निवसता रामेण, यदा रामः तस्मिन् वने आसीत्, दण्डकारण्ये जनस्थाने, तदा 14 सहस्राणि राक्षसां 14 सहस्राणि निहतानि। 14 सहस्राणि सहस्र राक्षसाः वधे हताः, रामेण हताः। एषा वार्ता श्रुता रावणेन। ततो ज्ञातिवधं श्रुत्वा रावणः क्रोधमूर्छितः सहायं वरयामास मारीचं नाम राक्षसम्। यदा खरदूषणादि राक्षसाः बन्धुमित्राणि रामेण हताः इति ज्ञात्वा, ज्ञातिवधं श्रुत्वा ज्ञात्वा रावणः क्रोधमूर्छितः, अत्यन्त कोपः रावणस्य जातः। यदा क्रोधः आगच्छति तदा बुद्धिः कार्यं न करोति। यदा सः कोपाविष्टः आसीत्, किं कर्तव्यता मूढत्वम् आसीत् तस्य। अतः एव अत्र क्रोधमूर्छितः इति अस्ति। मूर्छितः नाम मूढः इत्यर्थः। किं कर्तव्यता मूढः, किं करणीयम् इति तस्य मनसि चिन्तनमेव नास्ति। कारणं क्रोधः तस्य मनसि अस्ति। आक्रमणं कृतवान् अस्ति क्रोधः, अतः चिन्तनाशक्तः झटिति किं करोति? मारीचम् आह्वयति। हे मारीच, आगच्छतु, सहायं करोतु इति सहायं वरयामास मारीचं नाम राक्षसम्। यद्यपि बलवान् अस्ति रावणः, तथापि तस्य साहाय्यार्थं
मारीचम् आह्वयति। रावण इति शब्दस्य कः अर्थः? रावयतीति रावणः। पूर्वं वयं रामशब्दस्य व्युत्पत्तिं दृष्टवन्तः। रमयतीति रामः, सर्वान् आनन्दयति सः, किन्तु रावणः सर्वान् भाययति। तादृशः रावणः तस्य साहाय्यार्थं मारीचं नाम अन्य राक्षसम् आहूतवान्। आहूय कः विषयः इति उक्तवान्। सीता अपहरणीया, तदर्थम् आश्रमात् दूरं नयतु रामम् इत्यादिकम् उक्तवान्। मारीचः तु मायावी अस्ति, इच्छानुसारं रूपं स्वरूपं स्वीकर्तुं शक्तः। तादृशः सामर्थ्यवान् अस्ति इति कारणेन तस्य साहाय्यं स्वीकृतवान् रावणः। किन्तु मारीचः जानाति रामस्य सामर्थ्यं, बलं। कारणं यदा विश्वामित्रस्य यागसन्दर्भे यागरक्षणार्थं रामः लक्ष्मणः च तत्र उपस्थितौ, सुबाहुः अनन्तरं मारीचः द्वौ अपि विश्वामित्रस्य यज्ञे बाधां कर्तुम् आगतवन्तौ। तदा रामबाणेन सुबाहुः हतः। किन्तु मारीचः रामबाणेन पीडितः अपि, किन्तु न मृतः, न हतः। कथञ्चित् पलायनं कृत्वा गतवान्। इदानीं सः मारीचः रावणं वदति, मास्तु, चिन्तनस्य परिवर्तनं करोतु। रामस्य बलं भवान् न जानाति, अहं जानामि इति बहुवारं, बहुशः, सुबहुशः बहुवारं वारयामास। यद्यपि वार्यमाणः मारीचेन वार्यमानः रावणः, किन्तु सः न अंगीकरोति। मारीचः वदति, न विरोधः, बलवता रामेण विरोधः न अस्तु। तेन बलवता रामेण विरोधः ते न क्षमः। भवता न शक्यते। तादृश बलयुक्तः रामः, अतः तेन सह विरोधभावं मा प्रकटयतु, युद्धं मा करोतु इति निवारयति। स्वकीय अनुभव बलेन रामस्य शक्तिं ज्ञात्वा रावणं निवारयति। किन्तु रावणः तस्य वाक्यं स्वीकृतवान् वा, अङ्गीकृतवान् वा? अग्रिमश्लोके अनादृत्य तु तद्वाक्यं रावणः कालचोदितः जगाम सह मारीचः तस्याश्रमपदं तदा।
अनादृत्य तस्य वाक्यं तद्वाक्यं तस्य मारीचस्य वाक्यम् अनादृत्य तस्य वाक्यस्य उपरि आदरः नास्ति, अलक्ष्यमेव। भवान् किं वदति, मम शक्तिम् अहं जानामि किल इति तस्य वाक्यं न श्रुतवान् रावणः। एतत् किं सूचयति? कालचोदितः, कालेन प्रचोदितः सः। कालः नाम यमः इत्यर्थः। तर्हि रावणस्य कालः सन्निहितः, समाप्तप्रायः तस्य कालः। विनाशकाले विपरीतबुद्धिः इति वदामः किल। विनाशकालस्य आरम्भः जातः इत्येव सूचयति। अतः कालप्रचोदितः, कालचोदितः नाम कालप्रचोदितः। कालेन, कालः नाम समयः इत्येकः अर्थः, कालः नाम यमः इत्यर्थः। अतः रावणस्य वधं वधः शीघ्रं सम्भविष्यति इति सूचयति कालः। अतः तस्य मृत्युः शीघ्रं भविष्यति इति कारणेन साक्षात् यमः अपि तस्य प्रचोदनं कृत्वा सः सिद्धः अस्ति। कालशोचितः किं कृतवान्? तस्य आश्रमपदं, तस्य रामस्य आश्रमपदं यत्र निवसति तत् निवासस्थानं सः मारीचः जगाम। मारीचेन सहितः सः गतवान्। तत्र गत्वा किम् अभवत्? तेन मायाविना दूरम् अपवाह्य नृपात्मजौ जहार भार्यां रामस्य गृध्रं हत्वा जटायुषम्। मायाविना, मारीचेन दूरं नीताः, दूरं नीतौ कौ? नृपात्मजौ, दशरथात्मजौ, रामलक्ष्मणौ मारीचेन दूरं नीतौ। तत्र वयं जानीमः मारीचः स्वर्णमृगरूपेण तत्स्थानम् आगच्छति। स्वर्णमृगं दृष्ट्वा सीता आकृष्टा। मृगेण सह क्रीडितुम् इच्छति सीता। अतः मम निमित्तं स्वर्णमृगं स्वीकृत्य ददातु इति। अतः यथा गृहीतुं गच्छति रामः, एवं बहुदूरं धावति मृगः। मृगरूपे यः अस्ति मारीचः मायावी किल, सः। अनन्तरं दूरात् रामः जानाति एषः राक्षसः इति। बाणप्रयोगं करोति। तस्मिन् सन्दर्भे हे लक्ष्मण इति रामः यथा आह्वयति तथा सः शब्दं कृतवान्। इदानीं सीता श्रुत्वा रामस्य कष्टं जातम्, अतः भवान् गच्छतु इति लक्ष्मणः गतवान्। तस्मिन् सन्दर्भे रावणः तत्र आगतवान् इति कथां वयं जानीमः। तदेव तेन मायाविना दूरम् अपवाह्य नृपात्मजौ, नृपात्मजौ दूरम् अपवाह्य। यदा ते दूरं
तौ दूरं गतवन्तौ तदा रामस्य भार्यां जहार। रामस्य भार्यां सीतां जहार, अपहृतवान्। गमनमार्गे गृध्रः जटायुः निवारयति, तेन सह युद्धं करोति, किन्तु सः जटायुषं गृध्रं हत्वा पक्षच्छेदं कृतवान् रावणः। अतः जटायुः अधः पतितवान् इति वयं जानीमः। एवं मारीचस्य साहाय्येन सीतापहरणं कृत्वा गमनमार्गे जटायुषं हत्वा अग्रे सः गतवान्। अग्रे किम् अभवत्? गृध्रं च निहतं दृष्ट्वा हृतां श्रुत्वा च मैथिलीं राघवः शोकसन्तप्तः विललापाकुलेन्द्रियः। इदानीं यदा आश्रमपदम् आगच्छति रामः लक्ष्मणसहितं, तदा सीताम् अदृष्ट्वा सीतान्वेषणं कुर्वन् यदा गच्छति, मार्गे गृध्रं जटायुषं दृष्ट्वा, तस्य परिस्थितिं दृष्ट्वा, तस्य मुखात् रावणः सीतां नीतवान् इति वार्तामपि ज्ञातवान् रामः। निहतं गृध्रं दृष्ट्वा पक्षरहितं आसन्न मृत्युं दृष्ट्वा, गृध्रं जटायुषं दृष्ट्वा हृतां श्रुत्वा, सीता अपहृता रावणेन, मैथिलीं हृता मैथिलीं श्रुत्वा, मैथिली हृता अपहृता रावणेन इति वार्तामपि गृध्रद्वारा श्रुतवान् रामः। श्रुत्वा अत्यन्त शोकयुक्तः आसीत्। राघवः शोकसन्तप्तः, अत्यन्तं कष्टम् अनुभवति राघवः। रामः कष्टकारणेन, तस्याः वियोगकारणेन विललाप आकुलेन्द्रियः। तस्य इन्द्रियस्य निग्रहणं कर्तुम् अशक्तः, पूर्णतया शोक भरितः सः, शोकवशात् सः रोदनं करोति, विललाप। अस्मिन् सन्दर्भे चम्पूरामायणे कविः भोजः वाल्मीकेः उपरि एक आक्षेपम् उक्तवान् अस्ति। वाल्मीकिः कठोरहृदयः इति। वाल्मीकिः कठोरहृदयः वा? कथम् एतत् सम्भवति? तस्य कारणं सः वदति। इत्थं विलप्य दगितां विपिने विचिन्वन् रामो न तत्र धृतिमान् न च लक्ष्मणोऽपि। तादृग्विधामपि कथां कथयन् त्ववाचा
वल्मीक जन्म मुनिरेव कठोरचेताः। भोज महाराजः वाल्मीकि रामायणं पठितवान्। तत्र यदा सीता अपहृता रावणेन, सीतायाः वियोगकारणेन कथं कथं कष्टम् अनुभूतवान्, रोदनं कृतवान् रामः। खिन्नः रामः कथम् आसीत्, एवं बहुशः वर्णितवान् अस्ति वाल्मीकिः रामायणे। तद्दृष्ट्वा भोज महाराजस्यापि अत्यन्त दुःखम्। तादृग्विधाम् अपि कथाम् वाचा वक्तुमपि न शक्नुमः। चिन्तनं यदा कुर्मः रामस्य दुःखं कीदृशं दुःखमिति, तदा एव अस्माकं मुखतः वाक्यं नागच्छति, पदं नागच्छति, केवलम् अश्रुप्रवाहः एव भवति। किन्तु ताम् अवस्थां वर्णितवान् अस्ति वाल्मीकिः। कथं सः वर्णितवान्? स्ववाचा, स्वकीयवाचा स्वयं सः रामस्य परिस्थितिं वर्णितवान् अस्ति किल। अतः अत्यन्तं कष्टं, चिन्तनम् अपि कर्तुं न शक्नुमः रामस्य कष्टं। तादृश परिस्थितौ रामस्य कष्टं, विरहतापं वर्णितवान् अस्ति वाल्मीकिः। वल्मीक जन्म मुनिः कठोरचेताः एव। कठोरचेताः, कठोरहृदयः वाल्मीकिः रामस्य शोकं वर्णितवान् इति। नाम रामस्य शोकं वर्णयितुं न शक्नोमि। अतः रामायणे रामस्य शोकं, कष्टं वर्णितवान् अस्ति वाल्मीकिः। अतः तस्य पठनेन एव मम श्लोकः अस्ति, मम मनसि वाल्मीकेः उपरि सः कठोरहृदयः इति भावः आगच्छति। तर्हि अहं कथं वा वर्णयामि? अतः वर्णनं कर्तुं, वक्तुम् असमर्थः अहं। तस्य सामर्थ्यं वाल्मीकेः एव अस्ति। एवं वाल्मीकि रामायणे विरहतापं वर्णितवान् अस्ति वाल्मीकिः। तस्य चमत्कारेण भोज महाराजः चम्पूरामायणे उक्तवान् अस्ति, दयितां विपिने विचिन्वन् नाम अन्विष्यन्, प्रियां सीताम् अन्विष्यन् यदा कानने गच्छति तदा गृध्रं पश्यति, सः एव निवेदयति सीता अपहृता रावणेन इति। तः वार्तां ज्ञात्वा अत्यन्त शोकयुक्तः अग्रे किं कृतवान्? ततस्तेनैव शोकेन गृध्रं दग्ध्वा जटायुषम् मार्गमानो वने सीतां
राक्षसं संददर्शः ततः सीतायाः अपहरणं रावणेन कृतम् इति ज्ञात्वा सीताम् अन्विष्यन् गमनात् पूर्वम् अग्रे गमनपूर्वं जटायुषं गृध्रं जटायुषं दग्ध्वा तस्य अन्तिम संस्कारं कृत्वा अग्रे वने सीतां मार्गमानः सीतायाः अन्वेषणं कुर्वन् राक्षसं ददर्श एकं राक्षसं दृष्टवान् गमनमार्गे सः राक्षसं दृष्टवान् सः कः कबन्धं नाम रूपेण विकृतं घोरदर्शनम् कबन्धः इति तस्य नाम राक्षसस्य नाम तं राक्षसं दृष्टवान् तस्य रूपं कथमासीत् विकृतं घोरदर्शनं रूपम् रूपेण विकृतं यथा मनुष्यः भवति तथा न राक्षसः अस्ति तस्य रूपं तु विकाररूपम् अस्ति घोरं रूपम् अस्ति घोररूपं कबन्धस्य तत् दृष्ट्वा कबन्धः वस्तुतया एक गन्धर्वः एव किन्तु शापवशात् महर्षेः स्थूलशिरसः शापवशात् एतादृशं घोरं रूपं प्राप्तवान् चम्पूरामायणे तस्य स्वरूपं कथम् इति एकवाक्येन वदति पन्नगपति भोग भीषणाभ्यां भुजाभ्याम् इति भुजद्वयमस्ति पन्नगः नाम आदिशेषः यथा सर्पः भवति आदिशेषः भवति तादृश दीर्घः भवति भुजाभ्यां भुजद्वयम् अत्यन्त दीर्घं भवति तत् शापेन किम् अभवत् तस्य राक्षसस्वरूपं सः प्राप्तवान् राक्षसत्वं प्राप्तवान् तस्य आकृतिः विकृताकृतिः दीर्घहस्तौ मुखं तु उदरे भवति अतः यदा बुभुक्षा भवति तस्मिन् स्थाने ये गच्छन्ति राक्षसः किं करोति तस्य दीर्घहस्तेन तत्र ये आगच्छन्ति तान् गृहीत्वा तस्य मुखे स्थापयति नाम खादति तादृशं घोररूपं कबन्धस्य आसीत् तं घोररूपं दृष्टवान् कबन्धं नाम रूपेण विकृतम् अत्यन्त घोररूपं घोरदर्शनं कबन्धं नाम राक्षसं ददर्श रामः दृष्टवान् दृष्ट्वा किं कृतवान् तं निहत्य महाबाहुः ददाह स्वर्गतश्च सः तेन सह युद्धं कृतवान् तस्य अस्तोपरि वामहस्ते एकः दक्षिणहस्ते एकः नाम रामः दक्षिणहस्ते तिष्ठति अनन्तरं लक्ष्मणः अपरहस्ते तिष्ठति स्वखड्गेन हस्तच्छेदं करोति रामः हस्तच्छेदं करोति लक्ष्मणः च कबन्धस्य हस्तच्छेदं करोति
मरणावस्थायां सः कबन्धः प्रार्थनां करोति, मम दहनसंस्कारं करोतु इति रामं प्रार्थयति। तदनुसृत्य ददाह तस्य दहनक्रियां कृतवान् अस्ति रामः। एतस्मिन् विषये चम्पूरामायणे भोजः एवं वर्णितवान् अस्ति। तदनु धनुकबन्धेन आदरात् अर्थितौ तौ गिरितट भुवि देहतुः तस्य भीमं गिरितट भुवि देहतुस्तस्य भीमम् अकथयतथ शापापाय तुष्टः स रामं तपनतनय मैत्र्या मैथिलीं प्राप्नुयीति। तदनु हस्तच्छेद अनन्तरं धनु धनु इति पूर्वनाम। शापात् पूर्वं कबन्धस्य नाम धनु इति। अतः धनु कबन्धेन तेन आदरात् अत्यन्त विनयेन अर्थितौ तौ रामलक्ष्मणौ अर्थितौ प्रार्थितौ मम दहनक्रियां कुर्वन्तु इति। अनन्तरं तत्पूर्वम् अकथयत् सः उक्तवान् कीदृशः सः शापापाय तुष्टः। शापः अपगतः, तेन कारणेन सः सन्तुष्टः। सः धनुः नाम इदानीं कबन्धः, पूर्वं धनुः, सः गन्धर्वः रामम् उक्तवान्। किम् उक्तवान्? तपन तनय मैत्र्या मैथिलीं प्राप्नुहि इति। तपन तनयः नाम अत्र सुग्रीवम्। सुग्रीवस्य मैत्र्या तस्य साहाय्येन भवान् निश्चयेन मैथिलीं प्राप्नोति इति मरणात् पूर्वं कबन्धः उक्तवान् इति वर्णितवान् अस्ति। भोजमहाराजः चम्पूरामायणे। किन्तु अत्र तं निहत्य महाबाहुः ददाह स्वर्गतः सः। कबन्धं मारयित्वा अनन्तरं तस्य अन्तिमसंस्कारं दहनसंस्कारं कृत्वा कृतवान् रामः। तेन कारणेन स्वर्गतः सः स्वर्गं गतवान्, नाम पूर्व गन्धर्वस्वरूपं प्राप्तवान्। गन्धर्वस्वरूपेण सः रामम् उक्तवान् इति। अत्र चम्पूरामायणे किम् उक्तमस्ति? सुग्रीवस्य साहाय्येन भवान् मैथिलीं प्राप्नोति इति उक्तवान् इति। किन्तु अत्र स चास्य कथयामास शबरीं धर्मचारिणीं श्रमणीं धर्म निपुणाम् अभिगच्छेति राघव। सः कथयामास उक्तवान्। गन्धर्वः अस्य रामस्य कृते रामस्य समीपं कथयामास उक्तवान्। किम् उक्तवान्? शबरीम् अभिगच्छ।
मार्गे शबरी नाम एका अस्ति, तां पश्य, तस्याः स्थानं प्रति गच्छ इति। सा कीदृशी? धर्मचारिणी, धर्ममार्गेण जीवनं करोति सा। श्रमणी, सन्यासिनी। श्रवणः नाम सन्यासी इत्यर्थः। श्रमणी सन्यासिनी, धर्म निपुणा, धर्मज्ञा, धर्मे निपुणा नाम सर्वविध धर्मं सा जानाति। न केवलं जानाति इति न, धर्म परिपालनमपि करोति, स्वधर्मम् आचरति, धर्मज्ञा अस्ति, धर्म परिपालनं करोति। तस्याः आश्रमः, सन्यास आश्रमः। श्रमणीं शबरीं, शबरकुले कुले जातां ताम् अभिगच्छ। सा प्रतीक्षमाना अस्ति शबरी, रामस्य आगमनं प्रतीक्षमाना अस्ति शबरी। अतः इदानीं शबरीं दृष्ट्वा गच्छतु, शबरीं पश्यतु इति कबन्धः तस्य मरणात् परं गन्धर्वरूपेण यदा आसीत् तदा सः सूचितवान्, रामं निवेदितवान् इति अत्र उक्तमस्ति। स चास्य कथयामास शबरीं धर्मचारिणीं श्रमणीं धर्मनिपुणाम् अभिगच्छेति राघव। एवम् उक्तवान्। तदनन्तरं सोऽभ्यगच्छत् महातेजाः शबरीं शत्रुसूदनः, शबर्या पूजितः सम्यक् रामो दशरथात्मजः। सूचनानुसारं यदा अग्रे गतवान् सः अभ्यगच्छत्, शबरीं द्रष्टुम् अग्रे गतवान्। रामः, महातेजाः रामः, शत्रुसूदनः रामः शबरीं द्रष्टुम् अग्रे गतवान्, दृष्टवान्। शबरी सन्तुष्टा, शबर्या पूजितः सम्यक्। शबरी तस्य रामस्य सम्माननं कृतवती, फलादिकं दत्तवती। एवं रामः, दशरथात्मजः रामः शबर्या पूजितः, सम्यक् पूजितः। शबर्याः विषये रामायणे, वाल्मीकि रामायणे सुविस्तरं वर्णयति वाल्मीकिः। यदा सन्दर्भः भवति वयं पठामः। अतः कबन्धस्य वध अनन्तरं शबरीं द्रष्टुम् आगतवान्। शबर्याः दर्शनं जातं। शबरी रामस्य पूजनं कृतवती। अनन्तरं एतावत्पर्यन्तम् अरण्यकाण्डम्। अग्रे किष्किन्धाकाण्डस्य आरम्भः अस्ति। तत्र पंपा नाम नदी प्रवहति। पंपातीरे हनुमता संगतो वानरेणः हनुमद्वचनाच्चैव सुग्रीवेन समागतः। पंपातीरे आञ्जनेयस्य मेलनं जातम्। आञ्जनेयेन सह मेलनं जातम्। आञ्जनेयः रामस्य समीपं सुग्रीवस्य विषये उक्तवान्। अनन्तरं नयति। हनुमत् वचनात्
आञ्जनेयस्य वचनात् सुग्रीवेन सह समागतः संगमः जातः मेलनं जातम् अत्र पंपा विषये यदा वदति चम्पूरामायणे भोजः सतां बुद्धिमिव प्रसन्नां पंपाम् इति अत्यंत प्रसन्ना अस्ति निष्कलंका नदी सा कथमिव सतां बुद्धिमिव प्रसन्नां प्रसन्न हृदयाः भवन्ति बुद्धिमन्तः ज्ञानिनः एवं पंपा अपि निष्कलंका आसीत् एवं पंपातीरे आञ्जनेयस्य मेलनं जातम् आञ्जनेयवचनात् सुग्रीवेन सह मेलनं जातम् अग्रे किम् इति अग्रिमवर्गे वयं पश्यामः। महान् धन्यवादः महोदय, महान् सन्तोषः च। इदानीं रामभजनं भवति, तदनन्तरं वर्गस्य समापनम्। भगिनी न श्रूयते।
सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः। हरिः ॐ।